वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां कृते हार्दिकं स्वागतम् अभिनन्दनं च। अधुना लघुशब्देन्दुशेखर ग्रन्थस्य परिभाषा प्रकरणस्य सूत्रद्वयं समाश्रित्य व्याख्या प्रचलिष्यते। प्रथमं भवति आद्यन्तौ टकितौ इति सूत्रं, तदनन्तरं मिदुचन्त्यात् परः इति सूत्रम्। आद्यन्तौ टकितौ इति सूत्रस्य मुख्याः अंशाः भवन्ति। सूत्रार्थः: आद्यन्तौ टकितौ इत्यत्र द्वन्द्वसमासः न प्राप्नोति इति शंका, तत्र समाधानम्। आद्यन्तौ इत्यत्र द्वन्द्वसमासेपि कथं प्रत्येकम् अन्वयः भवति? समासोत्तरं प्रत्येकान्वयः लोके साधुः असाधुः वा? आद्यन्तौ टकितौ सूत्रस्य प्रवृत्तिस्थलं किम्? आद्यन्तौ टकितौ सूत्रं कस्य अववादः? चरेष्टः इति सूत्रादौ आद्यन्तपरिभाषायाः प्रवृत्तिः न वा? यत्र स्थानषष्ठी संभावना तत्रैव आद्यन्तपरिभाषायाः प्रवृत्ति भवति किम्? सूत्रे इतौ ग्रहणस्य प्रयोजनविचारः एवं च सूत्रस्य उदाहरणम् इत्यादयः विषयाः आलोचयिष्यन्ते। मिदुचन्त्यात् परः इति सूत्रस्य व्याख्यान प्रसंगे सूत्रस्य अर्थः, सूत्रार्थ विषये प्राचां मतं, प्राचां मतखण्डनम्, अत्र कः सिद्धान्तः? अचः इत्यत्र एकवचन निर्देशस्य संगति प्रदर्शनम्। समुदाय भक्त असौ इति भाष्यवचनस्य आशयः। मुञ्चति इत्यत्र अन्तावयव इति अंशस्य अप्रवृत्ति कल्पनम्। एवं मिदोचन्त्यात् परः इति सूत्रं षष्ठीस्थाने योगा परश्च इति सूत्रद्वयस्य बाधकम् इति एतद् विषयम् आधारीकृत्य चर्चा प्रचलिष्यति। अधुना आद्यन्तौ टकितौ इति सूत्रस्य अर्थविचारः अस्माभिः करिष्यते। आद्यन्तौ टकितौ इति परिभाषासूत्रं भवति। अनियमे नियमकारिणी परिभाषा। डह्सि धुट् इति सूत्रेण धुडागमः विहितः, तत्र टकारः इत्संज्ञकः। सीतुक् इति सूत्रेण तुगागमो विहितः, तुग् इति अत्र ककारः इत्संज्ञकः। आगमः मित्रवत् भवति। अत्र यः धुडागमो भवति सः कस्य अवयवः स्यात्? एवं च तुकागमः कस्य अवयवः स्यात् इति प्रश्नः आयाति। एतादृशः आगमः किं पूर्वतया अथवा परतया विधीयते इति अनियमो वर्तते। अतः आद्यन्तौ टकितौ इति परिभाषासूत्रेण आगम विषये नियमः कृतः। टिदागमः आद्यवयवः एवं च किदागमः अन्तावयवः स्यात् इति नियमः कृतः। अनेन सूत्रेण न किमपि विधीयते, परन्तु विधिसूत्रम् उपकरोति, नियमयति च इदम् आद्यन्तौ टकितौ इति सूत्रम्। अस्य सूत्रस्य अयमेव अर्थः भवति यत् अत्र सूत्रे पदद्वयम् अस्ति। आद्यन्तौ इति प्रथमा द्विवचनान्तं पदम्, टकितौ इति प्रथमा द्विवचनान्तं पदम्। आदिश्च अन्तश्च इति विग्रहे द्वन्द्वसमासे आद्यन्तौ इति रूपं सिद्ध्यति। इत्च इति एकशेषे इतौ इति रूपम्। तश्च कश्च इति विग्रहे
द्वंद्व समासे टकौ इति टकौ इतौ ययोः तौ टकितौ इति समस्तपदं निष्पन्नम् समुदायस्य उद्भूत अवयव भेद विवक्षया द्विर्वचनं भवति टकारस्य अकारः उच्चारणार्थः अकार विशिष्टस्य तस्य इत्वाभावात् द्वन्द्वान्ते श्रूयमाणस्य इतः प्रत्येकं संबंधो वर्तते अतः टीत् आदिः कीत् अन्तः इत्यर्थः संपद्यते तथा च टित्कितौ यस्य उक्तौ तस्य क्रमात् आद्यन्तावयौ स्तः इति सूत्रार्थः निष्पन्नः यम् उद्दिश्य विहितौ टकितौ सः अवयवी टित् आद्यवयो भवति कीत् अन्तावययो भवति आद्यन्तौ टकितौ इत्यत्र द्वन्द्व समासः न प्राप्नोति इति शंका जागर्ति यतो हि मिलितस्य न एकत्र अन्वयः इति नियमो वर्तते अत्र आदिपदार्थस्य टित्पदार्थे अन्वयो भवति अन्तपदार्थस्य च कित्पदार्थे अन्वयो भवति एकस्मिन् पदार्थे द्वयोः अन्वयाभावो दृश्यते एक पदार्थ अन्वयित्व रूप सहविवख्या नास्ति अतः द्वंद्व समासो न स्यात् इति शंका उदेति अर्थात सामान्यतः द्वंद्व समासः साहित्ये एव भवति साहित्यम नाम एकधर्मावच्छिन्नस्य एकधर्मावच्छिन्न संबंधेन एकधर्मावच्छिन्ने अन्वयः यथा घटपटौ पश्य इत्यादौ अत्र घटपट समुदायावच्छिन्नस्य कर्मत्वरूपैक संबंधेन दर्शन रूपैक क्रियायाम अन्वयो भवति अतः घटपटयोः परस्परं साहित्यम् अस्ति तथा च द्वंद्व समासः प्राप्नोति परन्तु आद्यन्तौ टकितौ इति सूत्रे आद्यन्तौ इति द्वंद्व समासः उपयुक्तो न भवति यतो हि आदि अन्त इति अनयोः शब्दयोः परस्परं साहित्यं नास्ति आदि इत्यस्य अन्वयः टित् पदार्थे अन्त इत्यस्य अन्वयः कित् पदार्थे किन्तु साहित्याय समस्यमान पदयोः एक संबंधेन एकस्मिन् पदार्थे अन्वयः आवश्यकः एवं च एकस्य इत् पदार्थस्य टकारे अपरस्य इत् पदार्थस्य ककारे अन्वयो भवति अतः अनयोः एकशेषोऽपि न स्यात् इति शंका उदेति अस्याः शंकायाः समाधानं नागेशः करोति यत् आद्यन्त समुदायस्य टकित समुदायार्थे अन्वयः करणीयः टकितौ आद्यन्तौ भवतः इति अर्थः स्यात् समुदायत्वावच्छिन्ने समुदायत्वावच्छिन्नस्य अन्वयः संभवति इत्थं साहित्यं प्रकल्प्य द्वन्द्वसमासो विधेयः इति नागेशाशयः आद्यन्तौ इत्यत्र द्वन्द्वसमासे विधानेपि कथं प्रत्येकम् अन्वयः स्यात् इति शंका जागर्ति यद्यपि समुदायत्वे अन्वये समासः द्वन्द्वसमासः उपपन्नः तथापि प्रत्येकम् अन्वयः न संभवति आदिपदार्थेन साकं टित्पदार्थस्य अन्तपदार्थेन साकं कीत्पदार्थस्य अन्वयः न प्राप्नोति यतो हि सविशेषणानां वृत्तेर्न वृत्तस्य वा विशेषणयोग न इति महाभाष्ये उक्तम् अस्ति एवं च पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति नियमेन एकदेशे अन्वयः निषिद्धः
तर्हि कथं प्रत्येकम् अन्वयः इति शङ्का। अस्याः शङ्कायाः समाधानं नागेशेन विहितं यत् समूहयोः अन्वयबोधोत्तरं यथासङ्ख्यमनुदेशः समानम् इति सूत्रारम्भसामर्थ्यात् प्रत्येकम् अन्वयः इति नागेशेन समाहितम्। अस्य अयमाशयः यत् लोके शत्रुं मित्रं विपत्तिं च जय रञ्जय भञ्जय इत्यत्र वाक्यार्थबोधे क्रमिकान्वय दृश्यते। अर्थात् शत्रुं जय मित्रं रञ्जय विपत्तिं च भञ्जय एतादृशः अर्थः अत्र विवक्षितः, न हि शत्रुः रञ्जय इत्यादि अर्थ विवक्षितः। यथा लोके एवं अन्वयः भवति तथैव शास्त्रेऽपि क्रमेण अन्वयः सिद्धः। एतदर्थं यथासङ्ख्यमनुदेशसमानम् इति सूत्रकरणं व्यर्थम्। अतएव यथासङ्ख्यसूत्रसामर्थ्यात् शास्त्रे समासोत्तरम् अपि क्रमिकान्वयः स्यात् इति ज्ञापयति। पदार्थः पदार्थेन अन्वयति न तु पदार्थैकदेशेन इति नियमेन एकदेशान्वयस्य वारणे अपि यथासङ्ख्यसूत्रसामर्थ्यात् प्रत्येकम् अन्वयः स्यात्, नास्ति तत्र कश्चन सन्देहः इति नागेशेन समाहितम्। समासोत्तरं प्रत्येकान्वयः लोके साधु असाधु वा इति तत्र विवादो दृश्यते। तदुपरि नागेशः कथयति एतादृशः प्रयोगः लोके असाधु, समासोत्तरं प्रत्येकान्वयः एवंविधः प्रयोगः लोके न इष्टः, तत्र क्रमेण अन्वयो न दृष्टः। अतएव भाष्यकृता पतञ्जलिना प्रोक्तं देवदत्तस्य अजा यज्ञदत्तस्य अविधनम् इति अर्थे अजाविधनौ देवदत्तयज्ञदत्तौ इति प्रयोगः लोके न प्रचलति। अस्ति चेत् कश्चित् पुरुषारम्भः अस्ति इति आह संख्यातानुदेशो नाम इति भाष्येन एतादृशः प्रयोगः शास्त्रे प्रचलितः। यथा संख्यसूत्रम् अत्रार्थे प्रमाणं, लोके तु एतादृशः प्रयोगः असाधु भाष्य विरुद्धत्वात्। तदनन्तरम् आद्यन्तौ टकितौ इति सूत्रस्य प्रवृत्तिस्थलं किं वर्तते, कुत्र आद्यन्तौ टकितौ सूत्रस्य प्रवृत्तिः भवति इति विचारः वर्तते। अकारककारयोः इत्संज्ञा त्रिषु स्थानेषु प्रवर्तते, यथा आगमे धातौ प्रत्यये च। परन्तु धातौ अस्याः परिभाषायाः उपस्थितिः न भवति, यतोहि आद्यन्तौ टकितौ षष्ठिनिर्दिष्टस्य इति भाष्यवचनात् यत्र स्थानषष्ठी प्राप्ता तत्रैव आद्यन्तपरिभाषा उपतिष्ठते। यथा धातौ स्थानषष्ट्यभावात् परिभाषा इयं न प्रवर्तते, प्रत्ययेऽपि इयं परिभाषा न प्रवर्तते, तत्रापि स्थानषष्ट्यभावात्। प्रत्ययः परश्च इति अधिकारो वर्तते, अधिकारप्राप्तपरत्वस्य बाधो भवेत्। गापोः ष्टक् बृहिशाल्योः ढक् इत्यादौ आनन्तर्य संबंधे षष्ठी भवति, न तु स्थान संबंधे षष्ठी। अतः अत्र यं परिभाषा न प्रवर्तते, केवलम् आगम विषये आद्यन्त परिभाषा उपतिष्ठते। आद्यन्तौ टकितौ इति सूत्रं कस्य अपवादः इत्यस्मिन् विषये विचारः विहितः। आद्यन्तौ टकितौ इति विषये द्वयोरेव सूत्रयोः प्राप्तिः भवति। षष्ठी स्थाने योगा इत्यस्य, प्रत्ययः परश्च इत्यस्य। तत्र
बाध्यशस्त्र अव्यवधान शून्यं शास्त्रं षष्ठीस्थाने इत्येव प्रत्ययः परश्च इति तु बाध्यषष्ठीस्थाने इत्यनेन व्यवहितः। पुरस्तात् अपवादाः अनन्तरान् विधिन् बाधन्ते नोतरान् इति एका परिभाषा वर्तते। पुरस्तात् पठितेन बाधकेन परपठितशास्त्रम् अवश्यं बाधनीयम्। स्मस्मात् परस्मिन् बाधनीये प्रथमोपस्थितत्वात् अनन्तरस्य अव्यवहितौतरस्य बाधेन सूत्रं चरितार्थं भवति। अतः तदुत्तरस्य व्यवहितस्य सूत्रस्य बाधकं न भवति इति अस्याः परिभाषायाः अर्थः। अनया परिभाषया आद्यन्तौ टकितौ इति सूत्रम् अव्यवहितस्य षष्ठीस्थाने योगा इत्यस्य एव बाधकं भवति। किं कारणम्? अपवादत्वात्। परन्तु प्रत्ययः परश्च इति सूत्रं व्यवहितत्वात् न बाधते। प्रत्ययः परश्च इति सूत्रं तु विप्रतिषेधे परं कार्यम् इति नियमेन परत्वात् आद्यन्तौ टकितौ इति सूत्रस्य बाधकं भवति। अत्र प्रश्नः समागच्छति यत् चरेष्ठः इति सूत्रे आद्यन्त परिभाषायाः प्रवृत्तिः न वा इति प्रश्नः। अत्र नागेशः कथयति चरेष्ठः इति सूत्रे आद्यन्तौ टकितौ सूत्रस्य प्रवृत्तिः न भवति। यतोहि चरेष्ठः इति सूत्रेण ट प्रत्ययो विधीयते। अत्र ट प्रत्ययस्य टकारः इति संज्ञकः, अतः अयं टित् प्रत्ययः। तित्वात् आद्यन्तौ टकितौ इति परिभाषया धातुः पूर्वं प्राप्नोति। प्रत्ययः परश्च इति अधिकारात् धातोः अनन्तरं प्राप्नोति। परन्तु विप्रतिषेधे परं कार्यम् इति परिभाषया प्रत्ययः परश्च इत्यस्य परत्वात् ट प्रत्ययः धातोः अनन्तरम् एव भवति। अतः चरेष्ठः इति सूत्रे आद्यन्तौ टकितौ परिभाषा न प्रवर्तते। यत्र स्थानषष्ठी संभावना तत्रैव आद्यन्त परिभाषायाः प्रवृत्ति भवति इति सिद्धान्तितम्। षष्ठी स्थाने योगा इति सूत्रस्य अपवादो भवति आद्यन्तौ टकितौ। अतः यत्र स्थानषष्ठी संभावना वर्तते तत्रैव आद्यन्तौ टकितौ इति सूत्रं प्रवर्तते। अतएव सिद्धान्तकौमुद्यां वृतौ यस्य उक्तौ इति लिखितम् अस्ति। अवयववाचिभ्याम् आद्यन्तशब्दाभ्याम् आक्षिप्तः अवयवी इति लभ्यते। अयमेव जस्य इत्यत्र यत् शब्दस्य अर्थः। सूत्रे इतौ ग्रहणस्य किं प्रयोजनम् अस्ति इति विचारः नागेशेन विहितः। मत्वर्थीयम् इन् प्रत्ययं विधाय टकितौ इत्यस्य स्थाने टकिनौ इति निर्देशः करणीयः स्यात् पाणिनिना। कुक् इत्यस्य ककारः नकार्यः पूर्वककारेण ककारवत्वात् अनिनः ककारो नोच्चारणीयः लाघवम् अपि भविष्यति इति मनसि निधाय नागेशेन उक्तं यत् इतौ इति किम् टुक् पर्यायेण आद्यन्तयोः मा भूत् इति उत्तरितम्। आदौ शिखरे प्रश्नः कृतः इतौ इति किम्, तत्र उत्तरं दत्तं टुक् पर्यायेण आद्यन्तयोः मा भूत् इति। अस्य अयमेव आशयो यत् इणोः कुक् टुक् सरि इति एकं सूत्रमस्ति। अनेन सूत्रेण कुक् टुक् च आगमौ विधीयते। टुकि
टकार ककारयोः उभयोः सत्वात् सकृदेव तयोः विधानं न संभवति। अर्थात एकस्मिन् समये आद्यवयः अन्तावयवश्च भवितुं नार्हति। पर्यायेण कदाचित् पूर्वं कदाचित् परं प्रवर्तेत, परन्तु ईत्पदसन्निवेशेन न कोऽपि दोषः स्यात्। टुक् इत्यत्र टकारस्य इत्संज्ञा न भवति, अतः टित्वाभावात् पर्यायतापत्तिः न स्यात्। टुक् इत्यत्र कित्वात् अन्तावयवो भवति। अन्तिमे अस्य आद्यन्तौ टकितौ इति सूत्रस्य किम् उदाहरणम् इत्यस्मिन् विषये चर्चा करिष्यते। टित् आगमस्य उदाहरणं भवति षटत्सन्तः। षट्सन्तः इति स्थिते डस्य धुट् इति सूत्रेण डकारात् परस्य सकारस्य धुट् आगमो विधीयते। असौ धुडागमः सकारस्य आदि अवयवः स्यात्, अन्तावयवो वा इति सन्देहो जायते। अत्र सूत्रमिदं समुपस्थाप्य व्यवस्थापयति यत् टिदागमः आगमिनः आदौ भवति। अतएव डकारात् परस्य सकारस्य आदौ धुडागमे षट् धुट् सन्तः इति स्थिते धकारस्य जस्त्वेन टकारे दकारस्य चर्त्वेन तकारे डकारस्य तु चर्त्वेन टकारे षटत्सन्तः इति रूपं सिद्ध्यति। किदागमस्य उदाहरणं प्राङ्ख्यु इति। प्राङ्ख्यु शशु इति स्थिते वङ्णः कुक्टुक्सरि इति सूत्रेण विकल्पेन कुकागमो भवति। अयं कुकागमः वकारस्य पूर्वं भवति परे वा इति सन्देहे आद्यन्तौ टकितौ इति सूत्रं व्यवस्थापयति यत् अयं कुगागमः डकारस्य परे भवति। तेन प्राङ्ख्यु इति स्थिते ककार सकारयोः संयोगे ख्यकारे प्राङ्ख्यु इति रूपं निष्पन्नम्। इत्थम् आद्यन्तौ टकितौ इति सूत्रस्य विचारः सञ्जातः। अधुना अस्य सूत्रस्य सारांशः उपस्थाप्यते। आद्यन्तौ टकितौ इति परिभाषा सूत्रं टिदागमः आदि अवयवः किदागमः अन्तावयवः स्यात् इति आगम विषये नियमः कृतः। आदिश्च अन्तश्च इति विग्रहे द्वन्द्व समासे आद्यन्तौ इति रूपम्। इत्स इति एकशेषे इतौ, तश्च कश्च इति द्वन्द्व समासे टकौ, टकौ इतौ ययोः तौ टकितौ। आद्यन्त समुदायस्य टकित समुदायार्थे अन्वयं विधाय द्वन्द्व समासस्य साधुत्वं विधेयम्। समूहयोः अन्वयबोधोत्तरं यथासंख्य सूत्र सामर्थ्यात् प्रत्येकम् अन्वयः भवति। समासोत्तरं प्रत्येकम् अन्वयः लोके न प्रचलति। एतादृश प्रयोगः लोके असाधु एव। आद्यन्तौ टकितौ इति सूत्रं षष्ठी स्थाने योगा इति सूत्रस्य अपवादः। प्रत्ययपरश्च इति सूत्रं परत्वात् आद्यन्तौ टकितौ इति सूत्रं बाधते। अतः चरष्ट इत्यादौ आद्यन्त परिभाषा न प्रवर्तते। अधुना मिदोचन्त्यात् परः इति सूत्रस्य व्याख्यानं करिष्यते। मिदोचन्त्यात् परः इति परिभाषा सूत्रम् अनियमे नियमकारिणी परिभाषा नपुंसकस्य झलचः इति सूत्रेण नुमागमो विहितः। तत्र मकारः इत्संज्ञकः, अतः नुमागमो भवति मित्। आगमः मित्रवत् भवति। ज्ञान जस् इति स्थिते जसस्थाने सी आदेशे कृते ज्ञान इ इति स्थिते नपुंसकस्य झलचः इति सूत्रेण नुमागमो भवति। अयं नुमागमः ज्ञानशब्दस्य कुत्र भवति इति सन्देहो जायते।
असौ मकार इत्संज्ञकः किं पूर्वतया उत परतया आहोस्वित् मध्ये वा विधीयते इति अनियमो वर्तते। अतः मिदोचन्त्यात् परः इति सूत्रं मित् यस्य विहितः तत्र अन्त्यात् अचः परतया प्रवर्तते इति नियमयति। अस्य सूत्रस्य कः अर्थः इति विचारः प्रचलति। अत्र सूत्रे चत्वारि पदानि सन्ति, यथा मित्, अचः, अन्त्यात्, परः इति। मित् इति प्रथमान्तं पदम्, अचः इति षष्ट्यन्तं पदम्, अन्त्यात् इति पञ्चम्यन्तं पदम्, परः इति प्रथमान्तं पदम्। आद्यन्तौ टकितौ इति सूत्रात् अन्तपदम् अत्र अनुवर्तते। मकारः इत् यस्य सः मित्, अचः इति षष्ट्यन्तं पदम्। निर्धारणे अर्थे षष्टि विभक्तिः विधीयते। अन्त्यः अर्थात् अन्तिमः अवयवः। तेन अचां मध्ये यो अन्त्यः तस्मात् परः तस्यैव अन्तावयवो मित् स्यात् इति सूत्रार्थः सम्पन्नः। सूत्रार्थ विषये प्राचां मतं। प्राचां मते अचः इति पञ्चम्यन्तपदं न तु षष्ट्यन्तम्। अचः इति अन्त्यात् इत्यस्य विशेषणता स्वीक्रियते। तथा च अन्त्यात् अचः परो भवति इति अर्थः सम्पन्नः। परन्तु एतादृशः अर्थः नागेशाय न रोचते। तस्य मतखण्डनं नागेशेन विहितम्। अन्त्यात् अचः परो भवति इत्यर्थ स्वीकारे यत्र अन्त्यभूतः अच वर्तते तत्रैव अस्याः परिभाषायाः प्रवृत्तिः स्यात्, यथा ज्ञानानि वनानि इत्यादौ। अत्र अन्त्यभूतः अच् भवति अकारः, अतः परिभाषायाः प्रवृत्तिः स्यात्। परन्तु जसांसि इत्यादौ अन्ते अच् नास्ति, सकाररूपः व्यञ्जनवर्णः वर्तते। अन्ते अचः अभावात् मिदोचन्त्यात् परः इति सूत्रस्य प्रवृत्तिः न भवति। तथा च अलोन्तस्य इत्यनेन सूत्रेण अन्त्यस्य स्थाने नुम् स्यात् इति दोषः प्रदर्शितः नागेशेन। एवं च सेमुचादीनाम् इदितो नुम् धातोः इत्यादि सूत्रैः मुचादीनाम् इदित् धातूनां च हलन्तत्वेन मिदोचन्त्यात् परः इति सूत्रस्य प्रवृत्तिः अपि न स्यात्। अस्मिन् विषये सिद्धान्तः प्रदर्शितः यत् अचः इति न पञ्चम्यन्तं पदम् अपि तु षष्ट्यन्तं पदम्। यतश्च निर्धारणम् इति सूत्रेण निर्धारणे अर्थे षष्टि विभक्तिः विधीयते। अतएव सिद्धान्तकौमुद्यामृतौ अचां मध्ये यः अन्त्यः इति लिखितम् अस्ति। अचां मध्ये अन्त्यत्वम् अचः विवक्षितं न तु समुदायस्य। अचः इत्यत्र यदि निर्धारणे षष्टि भवति तर्हि बहुवचनं स्यात्। कथम् एकवचननिर्देशस्य संगतिः इति विषये विचारः प्रचलति। अचः इति षष्टिविभक्तौ एकवचने रूपम्, एवं च निर्धारणषष्टि भवति। समुदायात् एकदेशस्य पृथक्करणं निर्धारणम्। अतः समूहवाचकात् एव निर्धारणविभक्तेः उत्पत्तिः स्यात्। एवं च अच् पदे अच्च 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 इति एवं एकशेषस्य आवश्यकत्वात् तत्र बहुवचनं वक्तव्यम्। तथा च सूत्रे अचः इति एकवचनान्तेन कथं निर्देशः कृतः इति प्रश्नः आयाति। वस्तुतः अत्र सौत्रत्वात् व्यत्ययो बहुलम् इत्यनेन एकवचनं विहितम्। यतोहि छन्दोवत् सूत्राणि भवन्ति इति नियमो वर्तते। अर्थात् अचः इत्यत्र एकवचनम् अविवक्षितम्। अचां मध्ये यो अन्त्यः इत्यत्र अचां पदस्य परिष्कारः आवश्यकः। अतएव नागेशः ब्रवीति
अचांग मध्ये अंत्योपि सा जात्यात् अच एव गृह्यते। परंतु अक्षर समामनाये अचांग मध्ये अंत्यः यः उकार तस्य अत्र ग्रहणं न भवति। यस्य समुदायस्य मित्संज्ञकः प्रत्ययो विहितः तस्य समुदायस्य एव स प्रत्ययो भवति। अर्थात यस्य समुदायस्य मित् विहितः तद घटक जावत् अच समुदायः तदन्तस्य अचः ग्रहणं भवति। यथा कुंडानि बनानि, कुंड शब्दात् जस् विभक्तौ जस स्थाने सी आदेशे कुंड शब्दात् नुमागमो भवति। अत्र कुंड समुदायात् मित्संज्ञकः नुम् विहितः तद घटक जावत् अच समुदायः उकारः अकारश्च तदन्तस्य अचः अकारस्य ग्रहणं भवति। अतः नुम् अकारस्य अन्तावयवः भवति। तेन कुंड न इ एवं भवति। ततः सर्वनाम स्थान दीर्घे कुंडानि इति रूपं निष्पन्नम्। अतएव समुदाय भक्तो असौ नोच्छहते अवयवस्य इगन्तानां विहन्तुम् इति भाष्यवचनं संगच्छते। तर्हि समुदाय भक्त असौ इति भाष्यवचनस्य कः आशयः इति जिज्ञासा उदेति। अचांग मध्ये जो अन्त्यः तस्मात् परस्य एव अन्तावयो मिथ्यात् इति मिदोचन्त्यात् सूत्रस्य अर्थः। अत्र तस्य इति पदेन अचः इत्यर्थः करणीयः। समुदायस्य अवयवः अच, अचः अवयवः मित् नुम् इति। एवं च अवयवावयवः स्वस्य समुदायस्य अवयवो भवितुम् अर्हति। तथा च त्रपुणि इत्यादौ दीर्घः सिद्ध्यति। त्रपु शब्दात् जस् विभक्तौ जस स्थाने सी आदेशे सकारस्य इत्संज्ञायां त्रपु इति स्थिते अत्र नुमागमः समुदायस्य अवयवो भवति। अतः त्रपून् इत्यत्र नकारान्तङ्गत्वात् सर्वनामस्थाने च संबुद्धौ इति सूत्रेण उपधायाः उकारस्य दीर्घः सिद्ध्यति। परन्तु पद विभज्य अन्वाख्यान पक्षे पंच अरत्नयः प्रमाणम् अनयोः इति अर्थे प्रमाणे अर्थे विधीयमानस्य मात्र प्रत्ययस्य लुक् भवति। ततः पंच अरत्नी सि इति स्थिते नुमागमे पंच अरत्निन् इ इति अवस्थायां केवलम् उत्तरपदम् अपि नकारान्तं जातम्। एवञ्च इगन्तत्वं तत्र नास्ति। येन इगंत काल कपाल भगाल सरावेषु द्विगौ इति सूत्रेण पूर्वपद प्रकृतिश्वरो न प्राप्नोति। अतः अवयवावयवः समुदाय अवयवः अनेन सिद्धान्तेन कार्यम् उपपन्नं न भवति। अतः तस्य इत्यनेन यस्य मित् विहितः तस्य समुदायस्य एव ग्रहणं कर्तव्यम्। अतः समुदायस्य अवयवः स्वीकर्तव्यः। नुमादीनां समुदाये अवयवत्वात् इगन्तत्व व्यवहारो न विहन्यते इति भाष्यस्य आशयः। समुदाय भक्तः नाम समुदायस्य अवयवः इत्यर्थः। अन्तावयवः इत्यर्थः कथं लभ्यते, तत्र कः उपायः इत्यस्मिन् विषये चर्चा प्रचलति अधुना। अचांग मध्ये यो अन्त्यः तस्मात् परः तस्यैव अन्तावयवो स्यात् इति सूत्रार्थः प्रतिपादितः। तत्र अन्तावयवः इत्यर्थः कथं सम्पन्नः इति जिज्ञासा उदेति। वस्तुतः आद्यन्तौ टकितौ इति सूत्रात् अन्तपदम् अनुवर्तते। तेन अन्तावयवः इत्यर्थः सञ्जातः। आद्यन्तौ टकितौ इति सूत्रे आद्यन्तौ इति समस्तपदम्। अतः तस्य समस्तपदस्य एकदेशस्य अन्त्यस्य अनुवृत्तिः न समीचीना पदार्थैकदेशत्वात्, परन्तु स्वरितत्व प्रतिज्ञाबलात् एकदेशस्य अनुवृत्तिः
संभवति। तत्र मुञ्चति इत्यत्र अन्तावयव इत्यस्य प्रवृत्तिः भवति न वा इति अंशस्य अन्तावयव इति अंशस्य आवश्यकता अस्ति न वा इति विचारः कर्तव्यः। मुञ्चति इत्यत्र से मुचादीनाम् इति सूत्रेण मुच् धातोः नुमागमो भवति। मुच् धातोः एकः एव अच् वर्तते। एकस्य एव अचः अच् समुदाय घटकात् अन्त्यात् अच्त्वं व्यपदेशिवत भावेन ज्ञातव्यम्। अन्त इति अंशस्तु बाधितत्वात् त्यज्यते। अयोग्यत्वात् अन्तांशस्य उपस्थितिः न भवति। एवं च फलाभावात् अवयवांशस्यापि उपस्थितिः न भवति। नकारे पदावयवत्वं तु तन्मध्यपतितन्यायेन विधेयम्। अतः मुञ्चति इत्यादौ अन्तावयव इति अंशः न संबध्यते इति सिद्धान्तः प्रदर्शितः नागेशेन। ततः मिदोचन्त्यात् परः इति सूत्रं षष्ठीस्थाने योगा परश्च इति सूत्रद्वयस्य बाधकम् इति विचारः प्रचलति। मद्विषये यत् यत् प्राप्तं तत् सर्वं मया बाध्यम् इति बाध्य सामान्य चिन्तापक्षो वर्तते। अस्मिन् पक्षे मिदोचन्त्यात् परः सूत्रं षष्ठीस्थाने योगा परश्च इति एतत् सूत्रद्वयस्य बाधकं भवति। स्नमः मित्करणम् अत्रार्थे प्रमाणम्। मित्करण सामर्थ्यात् परश्च इत्यस्य बाधो न समीचीनः। यतो हि स्नमादि प्रत्यये श्रवणार्थमेव मकारोच्चारणं भवितुम् अर्हति इति सन्देहो जायते। अतः नागेशः समाधत्ते तृणः इम् इति निर्देशात् इति पाणिनिना तृणः इम् इति सूत्रं विरचितं। तत्र तृणः इति पदस्य प्रयोगः कृतः। तत्र तृः धातोः स्नं विहितः। तृ धातोः अन्त्याच् अचः परस्य स्नं घटकनकारस्य विधानं कृतम्। अन्यथा प्रत्ययपरत्वात् तृणः इति प्रयोगः न स्यात्। अतः बाध्यबाधकभावः समीचीनः। एवं प्रकारेण मिदोचन्त्यात् परः इति सूत्रार्थः विचारितः। अन्ते तु अस्य सूत्रस्य सारांशः उपस्थाप्यते। मिदोचन्त्यात् परः इति परिभाषासूत्रं मकारः इत्यस्य समित् अत्र बहुव्रीहिसमासः। अचः इति षष्ट्यन्तं पदम्। अचः इति निर्धारणषष्ठी। अचाङ् मध्ये यु अन्त्यः तस्मात् परः तस्यैव अन्तावयो मिथ्यात् इति सूत्रार्थः। आद्यन्तौ टकितौ इति सूत्रात् अन्तपदम् अनुवर्तते। अचः इत्यत्र सौत्रत्वात् एकवचनम्। एवं च बहुवचनार्थे एकवचनम्। अच् इति समुदायस्य अवयवः। मुञ्चति इत्यत्र अन्तावयव इति अंशस्य प्रवृत्तिः न भवति। मिदोचन्त्यात् परः इति सूत्रं षष्ठीस्थाने योगा इति सूत्रस्य बाधकम्। मिदोचन्त्यात् इति सूत्रं परश्च इति सूत्रस्यापि बाधकम्। प्राचां मते अचः इति पंचम्यन्तं पदम्। नवीनानां मते अचः इति षष्ट्यन्तं पदम्। प्राचां मतस्वीकारे जसांसि इत्यादौ मिदोचन्त्यात् इति परिभाषा न प्रवर्तते। से मुचादीनाम् इत्यादौ अपि मित् परिभाषायाः प्रवृत्तिः न स्यात्। अतः अचः इति पंचम्यन्त व्याख्यानं न युक्तम् इति शम्।